ये जनाः LIC पॉलिसीं स्वीकुर्वन्ति तेषां योगक्षेमं वयं पश्यामः इति LIC जनाः वदन्ति। इत्युक्ते लघुवाक्यं विशालमाशयं भवति संस्कृते। इतोपि अस्ति आकाशवाणी बहुजनहिताय बहुजनसुखाय संस्कृतं भवति। BSNL किमस्ति BSNL टेलिफोन् अस्ति तेषाम् आप्तवाक्यम् आङ्ग्लभाषा इङ्ग्लिश् भाषया नास्ति संस्कृतं भवति। जानन्ति वा? के जानन्ति? कः जानाति? अहर्निशं सेवामहे उत्तमम् अहर्निशं सेवामहे। भारतसैनिकानां व्योमसेना अस्ति आकाशमार्गे गच्छन्ति तेषाम् आप्तवाक्यं किमस्ति? नवस्पृशं दीप्तं। नाविकसेनायाः आप्तवाक्यं शं नो वरुणः। वरुणदेवः इत्युक्ते जलस्य अधिदेवता इति सङ्कल्पः अस्माकं परम्परया सत्यम्। अतः नाविकसेना केन मार्गेण गच्छन्ति? तादृश भटाः सैनिकाः जलमार्गेण। अतः वरुणदेवस्य अनुग्रहं भवतु इत्येव आशयः। इत्युक्ते संस्कृतं विना जीवनं कष्टं। महात्मा गान्धीजी तस्य आत्मकथायाम् उक्तवान् प्रकाशस्य किरणम् अहं यदा न पश्यामि तदा अहं भगवद्गीताम् आश्रये। अस्माकं कण्डमवल्ली क्षेत्रे एतादृश केवलं संस्कृतसम्भाषणशिबिरं न मम लघु अभिप्रायः संस्कृतसम्भाषणशिबिरेण सह इदानीं मासे एकवारं वासरे एकवारं भवतां चिन्तनानुसारं पत्रालय संस्कृतपठनस्य अवसरः संस्कृतम् अग्रे वयं पठामः तेन सह मासे एकवारं सत्सङ्गमपि अत्र कुर्वन्तु आध्यात्मिकचिन्तनम् अत्र कुर्वन्तु। विविध आचार्याः धनं विना आगन्तुं सन्नद्धाः भवन्ति तदर्थम् एकः अवसरः। मन्दिरम् इत्युक्ते क्षेत्रं केवलम् आराधनालयः न अस्माकं सनातनधर्मस्य पोषणार्थम् अस्माकं समाजस्य उन्नमनार्थं निमित्तं भवतु एकैकक्षेत्रं सत्यं। तर्हि वयं मिलित्वा संस्कृतस्य रक्षणं वयं कुर्मः। अत्र भवन्तः अत्र समर्पणं कृतवन्तः पुष्पार्पणम् एकं चित्रमस्ति संस्कृतमातुः चित्रम् इति अस्माकं सङ्कल्पः। संस्कृतमाता इति सङ्कल्पः अस्ति। संस्कृतमातुः पोषणार्थम् अत्र नन्दना 10 दिनानि अत्र आगत्य पाठनं कृतवती। क्षेत्र कमिटी फीस् दत्तं वा? नास्ति। फीस् ददाति वा? धनं नास्ति। नन्दनायाः दृढप्रतिज्ञा अस्ति ग्रामं ग्रामं गत्वा वयं संस्कृतं पाठयामः। एका नन्दना नास्ति नन्दना सदृशा बहवः ज्येष्ठजनाः विश्वसंस्कृतप्रतिष्ठानस्य सङ्घटने कार्यं कुर्वन्ति। संस्कृतं पाठयन्ति संस्कृतपोषणार्थं कार्यं कुर्वन्ति। तदर्थं भवन्तः किमत्र धनसमर्पणं कृतवन्तः सत्यं। कोडुङ्गल्लूरे भवति अस्माकं सङ्घटनस्य किं कार्यालयः राज्यकार्यालयः संस्थान केरळस्य प्रधानकार्यालयः कोडुङ्गल्लूरे भवति। तत्र कोडुङ्गल्लूरु कार्यालयद्वारा कार्यालयम् इत्युक्ते आफीस् संस्कृतपठनस्य अवसरः। सङ्घटनस्य लक्ष्यम् एकमेव स्त्रीपुरुषभेदः नास्ति राष्ट्रीयभेदः नास्ति जातिमतभेदः नास्ति एकमेव लक्ष्यं संस्कृतं सर्वेषां भवति संस्कृतं सर्वत्र भवतु संस्कृतं सर्वेषां भवतु इत्येव। सूर्यभाषा भवति संस्कृतं देवभाषा संस्कृतं देवभाषा सर्वेषां जनानां कृते पाठनार्थं विश्वसंस्कृतप्रतिष्ठानं प्रतिज्ञाबद्धः भवति। अस्य संस्कृतसम्भाषणशिबिरस्य अनन्तरं का परिपाटी? अत्र शिबिरं समाप्तम्। इतः परं का परिपाटी? कार्यमावश्यकम्। अतः अत्रापि भवन्तः मासे एकवारम् अथवा वासरे एकवारम् आഴ്ചയിൽ ഒരിക്കൽ नास्ति चेत् प्रतिमासे एकवारम् अत्र उपविश्य संस्कृतपठनार्थम् अवसराः सन्ति। पत्रालय संस्कृतम् इति कश्चन कार्यक्रमः अस्ति काचन पद्धतिः अस्ति। पत्रालय संस्कृतं वीटिलिरुन्नु संस्कृतं पठिक्याम्। एकं पुस्तकम् अस्ति तस्य पुस्तकस्य मूल्यम् अत्र पञ्जीकरणं रेजिस्ट्रेशन् वयं कुर्मः। मलयाळे अस्ति संस्कृते अस्ति सर्वम् अस्ति। गृहे स्वयं भवद्भिः स्वयं पठितुं शक्यते। अन्यस्य सहायं न आवश्यकं। यदि सहायम् आवश्यकं चेत् एकं काण्टाक्ट् क्लास् अत्र भवति मासे एकवारं संशयनिवारणं
सर्वं समाप्य 6 मासानन्तरम् एका परीक्षा भविष्यति ഒരു परीक्षा सेण्टर् अत्रैव भवितुं शक्यते अत्र वयं परीक्षां लिखामः विश्वसंस्कृतप्रतिष्ठानस्य प्रमाणपत्रमपि प्राप्तुं शक्यते सत्यं यदि भवतां ताल्पर्यमस्ति चेत् अत्र वयं कार्यं चिन्तयामः संस्कृतपठनार्थं बहवः अवसराः सन्ति तर्हि एकं घोषणं कृत्वा समापयामः സംസ്കൃതത്തിൽ കളികളൊക്കെ കളിച്ചില്ലേ നിങ്ങൾ കുറേ കാര്യങ്ങളൊക്കെ സംസ്കൃതത്തിൽ ഘോഷണം എന്ന് പറയും നമ്മളല്ലേ എന്താണ് ഘോഷണം പരിചയമസ്തി വാ അത്ര ആസീത് വാ നാസ്തി അഹം ഏകം വാ വാക്യം അഹം വദാമി ഭവന്തः സംസ്കൃതഭാഷ इति केवलं वदन्तु पश्यामः जयतु जयतु संस्कृतभाषा वदन्तु जयतु जयतु संस्कृतभाषा स्पष्टं केवल अहं किमपि वदामि भवन्तः एकमेव वदन्तु संस्कृतभाषा जयतु जयतु संस्कृतभाषा उत्साहः नास्ति क्षीणमस्ति चाय आवश्यकं हॉर्लिक्स् किमपि उत्साहः जयतु जयतु संस्कृतभाषा वदतु वदने संस्कृतभाषा भारतभाषा संस्कृतभाषा भारतभूषा संस्कृतभाषा शास्त्रभाषा संस्कृतभाषा वेदभाषा संस्कृतभाषा अहं पठामि संस्कृतभाषा अहं लिखामि संस्कृतभाषा अहं वदामि संस्कृतभाषा माता वदति संस्कृतभाषा बालिका वदति संस्कृतभाषा बालक वदति संस्कृतभाषा युवकः वदति अहं वदामि वयं वदामः तत्र पश्य सर्वत्र पश्य जेतु जेतु शब्दः नास्ति जेतु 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 अस्तु सर्वेषां कृते विनीत नमस्कारः इतोपि वयं संस्कृतं पठामः संस्कृतस्य पोषणाय अस्माकं पैतृकस्य पोषणाय मिलित्वा वयं कार्यं कुर्मः जयतु संस्कृतं जयतु भारतं वन्दे मातरम्